बन्धुस्नेहं विजह्यां तव हि करुणया त्वय्युपावेशितात्मा सर्वं त्यक्त्वा चरेयं सकलमपि जगद्वीक्ष्य मायाविलासं नानात्वाद्भ्रान्तिजन्या सति खलु गुणदोषावबोधे विधिर्वा व्यासेदो वा कथं तौ त्वयि निहितमतेर्वीतवैषम्यबुद्धेः क्षुतृष्णालोपमात्रे सततकृतधियो जन्तवः सन्त्यनन्ताः तेभ्यो विज्ञानवत्वात् पुरुष इह वरस्तज्जनी दुर्लभैव तत्राप्यात्मात्मनस्यात्सु सुहृदपि चरिपुर्यस्त्वयि न्यस्तचेताः तापोचित्तेरुपायं स्मरति स हि सुरस्वात्मवैरी ततोऽन्यः तत्कारुण्ये प्रवृत्ते कयिव न हि गुरुर्लोकवृत्तेऽपि भूमन् सर्वाक्रान्तापि भूमेर्न हि चलति ततः स क्षमां शिक्षयेयं गृह्णीयामीश तत्तद् विषयपरिचयेऽप्यप्रसक्तिं समीरात् स्वाप्तत्वं चात्मनो मे गगनगुरुवशाद् भातु निर्लेपता च स्वच्छस्यां पावनोऽहं मधुरमुदकवद्वह्नि वन्मास्म गृह्णां सर्वानीनोऽपि दोषं तरुषु तमिव मां सर्वभूतेष्वेयां पुष्टिर्नष्टे कलानां शशिन इव तनोर्मात्मनोऽस्तीति विद्यां तोया दिव्यस्तमार्ताण्डा वदपि च तनुष्वेकतां त्वत्प्रसादात् स्नेहाद्व्यादात्थ पुत्र व्यसनमृतकपोतायितो मास्म भुवं प्राप्तं प्राश्नं सहेया क्षुधमपि शयुवः सिन्धुवस्यामगाधः मापप्तं योषिदादौ शिखिनिशलभवद्भृङ्गवत्सारभागी भूयासं किन्तु तद्वद् धनचयनवशान्माहमीश प्रणेशं मा भद्यासं तरुण्य गज इव वशया नार्जयेयं धनौगं हर्तान्यस्तं हि माध्वी हर इव मृगवन्मामुहं ग्राम्यगीतैः नात्यासज्जेय भोज्ये जुष इव बडिशे पिङ्गल वन्निराशः सुप्यां भर्तव्ययोगात् कुरर इव विभो सामिशो निर्लहन्ये वर्तेय त्यक्तमानः सुखमतिशिशुवन्निस्सहायश्चरेयं कन्याया एकशेषो वलय इव विभो वर्जितान्योन्यघोषः त्वच्चित्तो नावबुद्ध्यै परमिषु कृधि वक्ष्माभृदायानघोषं गेहेष्वन्यप्रणीतेष्वहिरिव निवस नन्दुरोर्मन्दिरेशं त्वय्येव त्वत्कृतं तं शपयसि जगद्दित्यो ननाभात् प्रतीयां त्वच्चित्तां त्वस्वरूपं कुरुत इति दृढं शिक्षये पेशकारात् विद्भस्मात्मा च देहो भवति गुरुवरो यो विवेकं विरक्तिं धत्ते सञ्चिन्त्यमानो मम तु बहुरुजा पीडितोऽयं विशेषात् हि मे देहमोहं त्यज पवनपुराधीश यत्प्रेमहेतोः गेहे वेत्ते कलत्रादिषु च विविशिता त्वत्पदं विस्मरन्ति सोऽयं वह्नेषु नो वा परमिह परतः साम्प्रतं चाक्षिकर्णा जग्जिह्वाद्या विकर्षन् यवशमतयितः कोऽपि न त्वत्पदाब्जे
दुर्वारो देहमोहो यदि पुनरधुना तर्हि निःशेषरोगान् हृत्वा भक्तिं दृढिष्टां कुरु तव पदपङ्केरुहे पङ्कजाक्षा नूनं नाना भवान्ते समधिगतमिमं मुक्तिदं विप्रदेहं क्षुद्रेह हन्त माम क्षिपविषयरसे पाहि मां मारुतेश क्षुद्रेह हन्त माम क्षिपविषयरसे पाहि मां मारुतेश।